तौ विप्र तं मुनिं समुपस्थितौ समाधिर्नाम वैश्योऽसौ स च पार्थिव सत्तमः कृत्वा तु तौ यथा न्यायम् यतार्हन्तेन संविदम् उपविष्टौ कथा काश्चित् चक्रतुर्वैश्य पार्थिवौ राजोवाच भगवन्स्त्वामहं प्रष्टुमिच्छाम्येकौ वदस्व तत् दुःखाय यन्मे मनसः स्वचित्ता यत्ततां विना मम त्वं गतराज्यस्य राज्याङ्गेष्वखिलेष्वपि जानतोऽपि यथाज्ञस्य किमेतं मुनिसत्तमा अयं च निकृतः पुत्रैर्धारैर्भृत्यैस्तथोचितः स्वजनेन च सन्त्यक्तस्तेषु हार्दी तथाप्यति एवमेव तथाहञ्च द्वावप्यत्यन्त दुःखितौ दुष्टदोषेऽपि विषये ममत्वा कृष्टमानसौ तत्किमे तन्महाभाग यन्मोहो नाज्ञानिनोरपि ममास्य च भवत्येषा विवेकान्धस्य मूढता ऋषिरुवाच ज्ञानमस्ति समस्तस्य जन्तोर्विषयगोचरे विषयाश्च महाभागा याति चैवं पृथक् पृथक् दिवान्धाः प्राणिनः केचिद् रात्रावन्धास्तथा परे केचिद् दिवा तथा रात्रौ प्राणिनस्तुल्य दृष्टयः ज्ञानिनो मनुजाः सत्यं किन्नु तेन हि केवलम् यतो हि ज्ञानिनः सर्वे पशुपक्षि मृगादयः ज्ञानं च तन्मनुष्याणां यत्तेषां मृगपक्षिणां मनुष्याणां च यत्तेषां तुल्यमन्यत्तथोभयोः ज्ञानेऽपि सति पश्येतान् पतङ्गाञ्चाव चञ्चुषु कर्णमोक्षात् धृतान्मोहात् पीड्यमानानपि क्षुधा मानुषा मनुजा व्याघ्रा साभिलाषास् सुतान् प्रति लोभात् प्रत्युपकाराय नन्वेत्तान् किन् न पश्यसि तथापि ममता वर्ते मोहगर्ते
ते निपातिताः महामाया प्रभावेण संसारस्थितिकारिणा तन्नात्र विस्मयक् कार्यो योगनिद्रा जगत्पतेः महामाया हरेश्चैषा तया सम्मोह्यते जगत् ज्ञानिनामपि चेतांसि देवी भगवती हि सा बलादाकृष्य मोहाय महामाया प्रयच्छति तया विसृज्यते विश्वं जगदे तच्चराचरम् सैषा प्रसन्ना वरदा नृणां भवति मुक्तये सा विद्या परमा मुक्तेर्हेतुभूता सनातनी संसार बन्ध हेतुश्च सैव सर्वेश्वरेश्वरी राजोवाच भगवन् काहि सा देवी महामायेति यां भवान् ब्रवीति कथमुत्पन्ना सा कर्मास्याश्चकिन्द्विज